गणेशपुराणं क्रीडाखण्ड नामोऽध्यायः। आहाहुहोर्भ्रमनिरासः। क उवाच अन्यत्ते कथयिष्यामि चरितं बालरूपिणः गजाननस्याघहरं शृणुष्वैकमनामुने। एकस्मिन् समये हुहुस्तुम्बुरुरेव च वीणागानरथवीणास्थाहरिपरायणाः शङ्खचक्र गदापद्मतुलसीदामभूषणाः गोपीचन्दनलिप्ताङ्गाः पीताम्बरधराशुभाः कैलासं गन्तुकामास्ते कश्यपस्याश्रमं ययुः अतिसम्मानितास्तेन पूजिताश्च यथाविधि। उवाच प्रणतस्तांसो नायासेन सतां दृशिः केन पुण्येन सञ्जाता धर्मार्थकाममोक्षदा। धन्यं तपोजनिर्माता पितरो ज्ञानमाश्रमः प्रयोजनं न जानेऽहं चलने तद्वदन्तु मे। इति तद्वचनं श्रुत्वा सम्पृष्टास्ते तमब्रुवन् कैलासं गन्तुकामानां जातं त्वदर्शनं हि नः दुरितं विलयं यातं जातं च सफलं जनुः। अदूरे परमसिद्धिर्विश्रान्ति परमाचनः अनुजानी गच्छामो गिरीशं द्रष्टुमुत्सुकाः। श्रुत्वा वाक्यानि तेषां तु पुनरुच्चे तपोनिधिः भुक्त्वा व्रजन्तु विश्राम्याप्यभुक्त्वेतो न को गतः। मज्जनाय जलं तेभ्यो दत्त्वा पाकमकारयत् देवार्चनरता स्नात्वा बभूवुर्मुनिसत्तमाः तेऽपि सम्पूज्य शर्वाणीं सर्वं विष्णुं विनायकम् रविं विष्णुमयं ध्याननिष्ठा आसन् मुहूर्ततः। तदा विनायको बालो रमित्वा बालकैर्बहिः आगतोऽन्तर्गृहं तावत् पञ्चमूर्तिं ददर्श सः। गृहीत्वा बहिरेवाशु चिक्षेपाग्निगृहं ययो भस्माङ्गराङ्ग सर्वत्र कृत्वा लीनो भवच्च सः। विसृज्य ध्यानं नापश्यन् मूर्तिस्थे पुरतस्थिताः। ततस्ते विस्मिता सर्वे परस्परमथाब्रुवन् केन दैत्येन नीता नो मूर्तय कर्महेतवः। गन्धर्वा राक्षसा यक्षा नेतुं मूर्ति किमागताः। किं वा सत्त्वपरीक्षार्थ अन्तर्धानं गता इमाः। ततः क्रोधेन महता कश्यपं प्रष्टुमागताः। भवद्गृहे कथं ध्याननिष्ठानां मूर्तयो गताः। क्रीडन्ति जातिवैरास्त आश्रमे इतरेतरं देवा बिभ्यति तत्कस्मात् आश्रमे दस्यवस्थिताः। इति श्रुत्वा वचस्तेषां कश्यपोऽतिरुषान्वितः
अभोजिनो विनिश्चित्ये मूर्तिप्राप्तिं विना च तान् तत शिष्यान् समाकार्य कश्यपो मुनिसत्तमः तानुवाच न मे जन्मा बध्यत्र तस्करोऽभवत् दैवादिदानीं को जातो दस्युस्तत्र वदन्तु मे क्रोधवाक्यं निशम्येत्थम् ऊचु शिष्य गुरुं प्रति न वयं तस्करा स्वामिन् पुत्रस्ते विदितस्तव दोषाणुवर्णने दोषा अस्माकं तन्न चक्ष्महे तेषां ब्राह्मीं समाकर्ण्य यष्टिहस्तो मुनिस्तदा पुत्रमन्वेषयन्यातो वह्न्यागारे ददर्शतम् तेषां पुरा समानीतो दृष्टस्ते शिवसन्निभः उवाच तत्समक्षं तं कश्यपक्रोधसन्निभः मूर्तिरानय शीघ्रं त्वं नो चेत् पुत्रमरिष्यसि मया न नीतास्थास्तात् प्रत्युवाच स निर्भयः ब्रवीषि शपथं यं तं तमेव करोम्यहम् एवं वदन् पितुर्भीत्या रुरोध भृशमर्भकः प्रसार्य वदनं भूमौ पतितो भृशविह्वलः जननी च तदा याता तामुवाच ततोर्भकः यदि मे भक्षिता देवा स्थर्ह्यास्ये दृश्येता मम प्रसारिते तथास्ये सा ददर्श विश्वमन्तरा विस्मिता मूर्छिता भूमौ पतिता भयविह्वला ततस्ते ददृशुस्तत्र गन्धर्वा कश्यपोऽपि च कैलासं शङ्करं साङ्गं वैकुण्ठं विष्णुमेव च ब्रह्माणं सत्यलोकं च शक्रं चैमावरावते सपर्वतवनाकीर्णां धरणीं लोकसंयुतां सरितसागरान् यक्षान् रक्षांसि पन्नगानपि वृक्षान् पक्षिगणांश्चैव भुवनानि चतुर्दश इन्द्रादि सर्वलोकांश्च पातालानि दिशो दश ततो माता प्रबुद्धा सा स्तनपानं ददौ मुदा न नाम कश्यपस्तं तु दृष्ट्वेत्थं विश्वरूपिणम् तर्कयामास मनसि साक्षादीश्वर एव यः अवतीर्णो मम गृहे तमहं ताडितुं गतः ततः स कश्यपप्राह भुज्यतामिति तान् प्रति नायं बालस्ताडयितुं मया शक्यो महाबलः विषयन्तोग्ररूपेण समष्टिव्यष्टिरूपवान् भवतां यदि शक्तिश्चेत् ताड्यतां मूर्तिहेतवे तवोचूर्ण वयं किञ्चित् भक्षयामस्तवालये अन्नं वा कन्दमूलादि पञ्चायतनमन्तरा इत्युक्तवन्तो ददृशुर्बालकं पञ्चधापिते शिवा शिवेरविषेभान् अनरूपं तमेव हि प्रणेमु स्थिरचित्तास्ते पुपूजोस्तुष्टुर्जगुः क्षणं ददृशुर्बालं क्षणं पञ्चस्वरूपिणम्
क्षणं महाभीतिकरं क्षणं तं विश्वरूपिणम् ततस्तस्मै निवेद्यान्नं षड्रसं बुभुजुश्च ते ततस्ते नुणुवुर्भक्त्या बालं तं विश्वरूपिणम् त्रयवोचो अज्ञानेन विमोहितं जगदिदं संसारचक्रे भ्रमन् नानाभेदधिया स्वरूपविमुखं नानाविधिभ्रामितम् नानापाशनियन्त्रितं निजकृतैः कुर्माङ्कुरैर्भ्रंशितं नानारूपमरूपमेकसगुणं हित्वा भवन्तं विभो अन्येत चरणारविन्दनिरता हित्वा फलं याजक आत्मानं स्वपरेषु वर्ष्मसु सदा सञ्चिन्तयन्तमलाः ते ज्ञानेन विधूय सर्वकलुषम् दग्ध्वाङ्कुरान् कर्मजाम् त्वामेवाशु विशन्ति सर्वसरिता भर्धिं यथा मेघजाः ये केचित् भजनानुरक्तमनसः सिद्धिं गता भूयसी ते तत्रैवं निमग्नमानसतया विस्मृत्य पादाम्बुजम् ते कृच्छ्रादुपरुह्य चोत्तमपदम् तस्मात् पतन्तो निजात् अक्षानान विदुर्विषं हि पिबतो हित्वा मृतं दुर्लभम् तस्मान्नो जननं भवेत् यदि शुभं यद्वा शुभं त्वं स्मृति रास्तां तत्र निरन्तरं शुभकरी भक्तिश्च दुःखनाशिनी एवं चेत् भ्रमतां कदापि भवेत् संसारपाथो निधोर् नस्तारो भवत कृपेक्षणवशात् सर्वात्मने ते नमः तवावताराण्ये कोऽपि शक्तो वेत्तुं कथं वा कतिचित् कदेति योगीश मायेश गुणेश भूमन् नमो नमस्ते भगवन् नमस्ते कवच एवं स्तुत्वा गतास्ते तु कैलासं गिरीशालयम् पञ्चायतनमर्चन्तो विस्मितबालचेष्टितम् पञ्चायतनमर्चन्तो विस्मितबालचेष्टितम् इति श्रीगणेशपुराणे क्रीडाखण्डे बालचरिते हा हा हू हूदि स्तुतिर्नाम नवमोऽध्यायः।